गोष्पदीकृतवारासिं मसकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मसकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं
मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलिलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलिलं यशोकवह्निं जनकात्मजायः
अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं
कृतवारासिं मसकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मसकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोज
मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का
नमामि तं प्राङ्गलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राङ्गलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं
मसकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मसकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम्
जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का। नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि। इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का। नमामि तं प्राञ्जलिराञ्जनेयम्
आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि। इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम्। अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का। नमामि तं प्राङ्गलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि। इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला
रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यम्
मुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का। नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम्। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम्। मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि। इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। गोष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम्। उल्लङ्घ्य सिन्धोः सलिलं यशोकवह्निम् जनकात्मजायः अदाय तेनैव ददाह लङ्का। नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारि
पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयूथमुख्यम् श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः। पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं
कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि इत्याञ्जनेयस्तुतिः सम्पूर्णम् ॐ शान्ति शान्ति शान्तिः पुष्पदीकृतवारासिं मशकीकृतराक्षसम् रामायणमहामाला रत्नं वन्दे नीलात्मजम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धुसलिलं सलीलं यशोकवह्निं जनकात्मजायः अदाय तेनैव ददाह लङ्का नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहम् पारिजाततरुमालवासिनं भावयामि पवमानवन्दनं भावयामि पवमानवन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं भाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि श्रीरामदूतं शिरसा नमामि
स्तुतिः सम्पूर्णम्। ॐ शान्ति शान्ति शान्तिः।